व्यापोहति न संशयः। श्रीराम राम रामातिथिर्विष्णु तदा वाराणसी भगवतः आदिपुरुषस्य आज्ञया प्रवर्तमानस्य अद्य ब्राह्मणः द्वितीयपरार्थे चान्द्रमानेनां प्रभवादिषष्ठसंवत्सराणां मध्ये स्वस्ति श्री विश्वावसुनाम संवत्सरे दक्षितौ श्रीमान् చెప్పుకోండి. మనుషుల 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 చెప్పుకోండి. तेषां सा कुटुम्बानां क्षेमस्थैर्य धैर्य विजय अभय आयुः आरोग्य गोशर्वशाच्च ये ग्रह स्थिति भाव आलोक योग कारकता च कुल शुभ फल पदार्थत्व सिद्ध्यर्थम आयु आरोग्य सौभाग्य बल श्री द्वारा क्षिप्रमेव आरोग्य सिद्ध्यर्थम सकल कार्यान् शीघ्रमेव जयानुकूल्य सिद्ध्यर्थम राजस्थाने सभायं वा विवादे मम विचार्थं मम शत्रुता यंत्र तंत्र सर्व प्रयोग नाशार्थम महाप्राणासकुटुम्बस्य श्री मखिलांड कोटि ब्रह्मांड नायक सच्चिदानंद स्वरूपिणी श्री लक्ष्मी नारायण सहित श्री महाकाली महालक्ष्मी महासरस्वती संयागम अहं करिष्ये। धियो यो नः प्रचोदयादोमग्निमिद्वान् ॐ भुवर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि। धियो यो नः प्रचोदयात्। ॐ आदित्येन मनन्यस्वाहा। ॐ हनुमतेन मनन्यस्वाहा। ॐ सरस्वतेन मनन्यस्वाहा। ॐ देवसवीतपसु गन्धर्वो गन्धर्वके हेतुपुणातु। ॐ अग्नि नमः। ॐ उतावनाय नमः। उताशमुकोपाभिमुकोपवा सुमुकोपवा प्रसन्नो वरदो वा यदुक्त जिह्मार्गृणा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थवरदया चास्मान् प्रजाया प्रशुभिर्ब्रह्मवचसे नानादीन समेदय स्वाहा। इदमग्नेयजातवेदसे। ॐ समिनाकृतर्योत्यदमग्नेयजुहोतन स्वाहा। इदमग्नेयजातवेदसे वर्धयामि स्वाहा। इदमग्नेयजातवेदसे इदं नमः। ॐ नारायण नमोस्तुते स्वाहा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते स्वाहा। ॐ हरि ओं हिरण्यवेद मावः स्वाहा। ॐ श्रीं महालक्ष्मी अत्यधिष्ठदशाङ्गुलं स्वाहा। ॐ श्रीं महाविष्णु यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणां स्वाहा। ॐ श्री पूर्वां रतमध्याम् अस्तिनाद प्रबोधिनीं। ॐ श्री महालक्ष्मी नमः। एतावानस्य महिमां। ॐ श्री महाविष्णुवे नमः। ॐ सोऽस्मितां हिरण्यं तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपभये श्रियं स्वाहा। निर्मेणस्य इद्म शरद्दवि स्वाहा। ॐ श्री महाविष्णुवे नमः। उपैतु मां देवसखः कीर्तिश्रद्धिं ददातु मे स्वाहा। ॐ श्री महालक्ष्मी नमः। सप्तास्यास्पन्तहृदयः त्रिसप्तः समिद सर्वां निर्नुद मेऽग्रः स्वाहा। ॐ श्री महालक्ष्मी नमः। ऋषयश्च स्वाहा। ॐ श्री स्वाहा। ॐ श्री महालक्ष्मी नमः। तस्मै मयि श्री शयतां यशः स्वाहा। ॐ श्री महालक्ष्मी नमः। तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरेन्ता एकेचो भयादतः गावो हजिग्निरि तस्मात् तस्मात् जाता अजावयः स्वाहा। ॐ श्री आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावः स्वाहा। ॐ श्री बाहु राजन्यकृतः ओरोदनस्य द्वैषान् पद्यागुं शूद्रो अजायत मावः स्वाहा। ॐ श्री महालक्ष्मी नमः। चन्द्रमा मनसो धातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत स्वाहा। ॐ श्री महानीरन्तरिक्षं शीर्षौ जौ समवर्तत पद्यां भूमिर्दिशः श्रोत्रान् तथा लोकागम् अकल्पयन् स्वाहा। ॐ श्री महाविष्णुवे नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थाय नमस्ते स्वाहा। ॐ हरि ओं अस्य श्री नारायण महामन्त्रस्य बापने पुरुषोत्तमाय कनिष्ठकाभ्यां नमः स्वाहा। ॐ धियो यो न प्रचोदयात्। ॐ भूर्भुवः दिग्बन्धः स्वाहा। उद्यदासङ्काशं पीतवासां चतुर्भुजं शङ्खचक्र गदापाणिं ध्यायत् लक्ष्मीपति हरिं त्रैलोकदारसकलं तदुपरिकरणं तत्र वानन्दभोक्तन्मध्ये पद्मांशकृतं करगाभूतभैरं तत्र नारायण प्रद्याता नारायण नमोस्तुते स्वाहा। नारायण परं धाम ध्यानम नारायण पर नारायण परो धर्मान् नारायण नमोस्तुते स्वाहा। नारायण। పరో దేవో విద్యన్నారాయణ పర విశ్వాన్నారాయణ సాక్షాన్ నారాయణ నమోదే స్వాహ. నారాయణ ఫలం ముఖ్యం సిద్ధిర్ నారాయణ సుఖం హరిర్ నారాయణ శుద్ధో నారాయణ నమోదే స్వాహ. పారదంత్రాపి సదా దోషైరా సృష్టి రూపాయ నారాయణ నమోదే స్వాహ. వేద శాస్త్రార్థ విజ్ఞాన సాగ్ధి భక్తైక గోచర నారాయణ నమస్తేస్తు మాముద్ధవర్ణ పవర్ణ వా స్వాహ. నిత్యానంద మహోదార జరా ప్రజగర్భే నారాయణ నమస్తేస్తు మోక్ష సామ్రాజ్యదాయినే స్వాహ. బ్రహ్మస్తంభ పర్యంతం అఖిలాత్మాశ్రయ సర్వభూతాత్మా భూతా పక్షార్థ పురుషార్థ ప్ర నారాయణ నమస్తేస్తు ప్రణస్తేస్తు నమో నమః స్వాహ. నారాయణ త్వమేవ సారాకర్ష భజామి కాదద్భోగోదక స్వాహ. భావార్థ భావ సంఖ్య తదా ప్రతివర్గ నమః స్వాహ. తదశ్చర్మాత్రం సావే సర్వకామ తమేవ సేవత్వమే లక్ష్మీపతి చేతాదినాపుతం ప్రతి లక్ష్మీపతి సర్వసంకల్ప ఉత్తర ఓం హ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. ఓం హ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. ఓం హ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. ఓం శ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. ఓం శ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. ఓం శ్రీం హ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. ఓం శ్రీం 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 హ్రీం హ్రోం ఓం నమో నారాయణ స్వాహ. ఓం శ్రీం హ్రీం హ్రోం ఓం నమో నారాయణాయ స్వాహ. శ్రీ మహాలక్ష్మీ ఉదయ స్తోత్ర మహామంత్రస్య భార్గవర్షి అనుష్ఠుప్చందాం సద్యా శ్రీ మహాలక్ష్మీ సహిత నారాయణ దేవత శ్రీం బీజం హ్రీం శక్తి ఐం కీలకం స్వాహ. హ్రీం బీజం ఇది గుహ్య స్వాహ. హ్రీం శక్తి ఏమైతి పాదయో స్వాహ. ఐం ఫలాన్ విద్మోదు మోదు మోద పాదపర్యంతం స్వాహ. ఓం శ్రీం హ్రీం ఐం కటపస్వాని స్వాహ. ఓం శ్రీం భువర్భ స్వర దిగ్బంధ స్వాహ. పీతపస్తం తోరణ పద్మాసం ధ్యానం లక్ష్మీ దాన్ మంత్ర దేవ స్వాహ. మాతలుంగ గదాగైడే పాణవ పాత్ర నాగలింగం చమన బిపతమూర్త వే స్వాహ. వందే పరమేవిచ ప్రేత సరేజ వే స్వాహ. సమస్త సంపదమాసం సమస్త కళ్యాణ కర్మా శ్రీ యమ స్వాహ. సమస్త స్వాహ. దీనాత్ విచ్ఛేద కుటుంబమాం త్రీ స్వాహ. విష్ణు సుబ్రహ్మణ్య వర్ణాస్త్ర వందే కమలాక్షణే స్వాహ. అంబ పరసకర్మణ దాతేన ధనదాన సమృద్ధాయి స్వాహ. శక్తేన సస్యకరం చిదాయ రత్నేన శ్రీరతోరాయి స్వాహ. భక్తేన మతు భవసాగరతాయ స్వాహ. ధృత్యేన మమ దుర్గతి పంజనాయ గత్యేన వరసతిగాయ స్వాహ. దేవేన మతు వివేకనాచితాయ భూతేన గుణాతి వినాయకాయ స్వాహ. శాంతేన తరణిధర వల్లభాయ పృష్ఠేన పురుషులగా స్వాహ. ఓం గ్రాం గ్రీం గ్రేం గ్రైం గ్రోం గ్ర గురు స్వాహ. తావన్నిత్య మమ సత్రతి స్వాహ. భవదావేశ భాగ్య భాగ్యనసి పాత్ర తత్ప్రాద వెనులోక మాతృ స్థిరే లక్ష్మీ సమాగచ్చమాగత నారాయణ కుమార్ సభా దృష్టాలోకయా స్వాహ. సప్తలోక స్థితి లక్ష్మిత్వం మమాగచ్చన్ భవతాత్రుడు అజితపదా భాస్వాం. ఏత దీపస్థితి శరమచోదే విష్ణు జగన్మాత ప్రసీద మే స్వాహ. సంపూర్ణ కీర్తి కౌశల పుడాపన స్వం స్వాహ. వాదార్థ శ్రీ గోలోకోత్సవ స్వాహ. స్వాహ. ఓం హ్రీం హ్రీం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం హ్రీం హ్రీం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం హ్రీం హ్రీం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం హ్రీం హ్రీం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం హ్రీం హ్రీం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం హ్రీం హ్రీం ఐం క్లీం త్వం ఓం మహాలక్ష్మీ కమలార్థమోయిన స్వాహ. ఓం సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్ర్యంబకే దేవి నారాయణ నమోస్తుతే స్వాహ. ఆవాహయామి. ఓం హ్రీం చండికాయ నమః సర్వోపచార పూజాం సమర్పయామి. కురు కురు స్వాహ. ఓం హ్రీం క్లీం క్రీం క్రాం క్రీం చండికే విశాపన ఉగ్రం కురు కురు స్వాహ. ఓం స్వాహ. ఓం హ్రీం క్లీం క్రీం క్రాం క్రీం చండికే దేవి శాపనాశానుగ్రహం కురు కురు హ్రీం సప్తదశి చండికే ఉత్తీర్ణం కురు కురు స్వాహ. ఓం హ్రీం క్లీం హ్రీం సప్తదశి చండికే ఉత్తీర్ణం కురు కురు స్వాహ. ఓం హ్రీం క్లీం ఓం హ్రీం క్లీం హ్రీం సప్తదశి చండికే ఉత్తీర్ణం కురు కురు స్వాహ. ఓం హ్రీం క్లీం హ్రీం. देव्यातु कवचं पुण्यं शत्रुन्नशं महामुने स्वाहा प्रथमं शैलदुर्गं स्वाहा पंचमं स्कन्दमादेवी षष्ठं कात्यायनीति च सप्तमं तेषां जायते किञ्चित् शुभं रणसङ्कटे नापदन्तस्य पश्यामि स्नेहदुःखाभयं नहि स्वाहा ऐष्टुभक्तवारूढा वैष्णवी गरुडासना स्वाहा माहेश्वरी वृषारूढा कौमारी शिवाना स्वाहा लक्ष्मी पद्मासना देवी पद्मास्ता हरिप्रिया स्वाहा सहस्रारूढा सर्वाभरणभूषिता स्वाहा इत्येता मातरा सर्वा सर्वयोगा समन्विता नानाभरण शोभाढ्या नानारत्नापशोभिता स्वाहा दृश्यजाय भक्तानामभयाय च धान्यवितायुधानि देवानां चैताय वै स्वाहा नमस्ते सोऽहं देवी दृष्टेक्षे शत्रूणां भयवर्धिनि प्राचां रक्षन्तु मामेन्द्रे यज्ञेयामग्नि एवं दशवतो रक्षेत् चामुण्डा चलवान अधीनावामपार्श्वे तु दक्षिणे अपराजिता शिखारी ललाटे च भ्रुवौ त्रिनेत्रादा भ्रुवोर्मध्ये यमघण्टादनादिके शङ्किनी चक्षुषोर्मध्ये ज्योतयोद्वारमण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके रक्षेत मे सर्वमङ्गल देवाय भद्रकाली च पृष्ठवंशे चतुर्दरे स्वाहा नीलग्रीवाभये कण्ठे नलां नलगोपरे कण्ठनी रक्षति बाहुर्नीन्द्यवासिनि जङ्गे महाबला रक्षे सर्वकामप्रदायिनि स्वाहा गुल्मयोर्नारसिंहे च पेदधुष्टे मिदौदरे पादाङ्गुली श्रीधरां नरां कंसाकराली च केशवाचारां रक्तवज्रावधां मांस अस्तिमेदहंसि पार्वती पद्मकोपे कपे चूडां निस्तदा ज्वालामयी नखज्वालां विद्या सर्वसन्धिजो स्वाहां शुक्रं ब्रह्मणि मे रक्षति चायं चात्रीश्वरी त्वाम् अहङ्कारा मनोबुद्धिं रक्ष मे रसं रूपं च गन्धं च शब्दं स्पर्शं च योगिनीं सप्तं रजस्तमिच्छे रक्षेन्नारायणी सदा स्वाहाम् आयुर्मे रक्ष वाराय फलं प्राप्यते भूतले पुमान् निर्भयो जायते मत्वा सङ्ग्रामे स्वापराजितः स्वाहाम् त्रैलोक्ये तु भवेत् पूजा या प्रणतो नित्यं निसन्दं शब्दध्यानविदः दैवी कला भवेत् तैषा त्रैलोक्ये अपराजितः स्वाहाम् जीवितरक्षा शतं साङ्ग्र अपमुद्धिवर्जिता नलादागिनी तदा स्वाहाम् अन्तरिक्षाचरो घोरो रागिण्यच्छा महाबला ग्रहभूता विदाच मण्डितभूतले स्वाहाम् जपे सप्तशतीं चण्डीं कृत्वान्तकवचाम्बरां यतसि पुत्रपौत्रे देनते परमहंसां यतेश्वरैरवदुर्लभं स्वाहाम् परापमदि पुरुषो नित्यं महामाया प्रसादतां लभते परं रूपं शिवेन मोदते स्वाहाम् अस्य गोप्तं रक्ष पार्वती स्वाहाम् यस्कुञ्जिकाया देवी हीनां सप्तशतीं पठे स्वाहाम् न तस्य जायते सिद्धिररण्ये रोदनं यदा स्वाहाम् अस्य समस्तने स्वाहाम् अग्निवायु सूर्य तत्तेभ्यो नमः नाभौ स्वाहाम् ॐ ऐं अङ्गुष्ठाभ्यो नमः स्वाहाम् ॐ रिक्तजनाभ्यो नमः स्वाहाम् ॐ क्लीं मध्यमाभ्यां नमः स्वाहाम् ॐ चामुण्डायाम्बिकाभ्यो नमः स्वाहाम् ॐ विच्चे कनिष्ठकाभ्यो नमः स्वाहाम् ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे कर्तरकरौष्ठभ्यो नमः ॐ नमः स्वाहा ॐ चरणवये स्वाहा अदतिज्ञास ॐ क्लीं दक्षिणाय नमः स्वाहा ॐ कामैरत्ये नमः स्वाहा ॐ पश्चिमाय नमः स्वाहा ॐ वायुवे नमः स्वाहा ॐ ऐं दिक्षे नमः स्वाहा ॐ विच्चे ईशं दीक्षा शङ्खं सन्तति करे नीलस्मतुमास्य सेवे महाकालिकां यामस्तौ सर्वे हरो कमलो देवे शैवमर्दिनी महामाता स्वाहा कंठाशूलहराणि नमस्ते सकलसदाय ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे स्वाहा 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 ह्रीं क्लीं चामुण्डाय विचे स्वाहा ॐ ऐं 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 ह्रीं क्लीं चामुण्डाय विचे स्वाहा ॐ चामुण्डाय विचे स्वाहा ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे स्वाहा ॐ समुत्पाद्यः कुलिशा अमराधिपः ददौ तस्य सहस्राक्षो घण्टाम् ऐरावताग्रजात्वा। आनन्दायमोदण्डं पादम् अमृतदधौ प्रजापतिश्चाक्षमालं ददौ ब्रह्माकमण्डलं स्वाहा समस्तरोमकूपेषु निजरस्मिन् दिवाकरः सदाशुभ्रं घेयूरं सर्वबाहुकं नूपुरविमलं तद्वद्ग्रैवेकमुत्तमं निर्मलं स्वाहा अस्यान्यनेकरूपाणि तया अपेत्यं च दंशनम् अम्लानपङ्कजां मालं शिरस्सुरपि चापरं स्वाहा अदुदज्जलदित्तस्य पङ्कजं चातिशोपणं हिमरादि हंसकीर्तिपुण्या मंगला सुभगा सौंदर्या दीप्ति श्री मालसुरचण्डिका प्रेतां सर्वापराशमनार्थ कर्पूरनीराज समर्पयामि स्वाहा माणेतु स्वनैने महिषासुरः मायुषेण स्वरूपेण त्रासयामास तान् गणान् स्वाहा काञ्चितुण्डप्रहार सकल भुवन सदाशिव प्रियंकरी नारायण मनो श्री महालक्ष्मी देवी सप्तचण्डिका प्रेतं सर्वापराशमनार्थ कर्पूरनीराज समर्पयामि स्वाहा। ॐ कलाभद्राङ्गदाक्षैरभिकल्पयदां मौलिबद्धेन्द्रेकां शङ्कर తిరువనామకే మహాలక్ష్మి కుంకుమార్చిత పుష్పే అభ్యర్థం భోగి బలమనాగవలి దళయతే సమ్మిక వృగతం మాం సమర్పయామి స్వాహ. అని దివ్యమంగళ గోపేన భగ చతుర్వింశ తన్మంత్ర చతురాధ్యాయ దేవత సకల భువన పరిపాల రోగ శోకారణ తారణ భక్తజన పుణ్యభాగ పరిపాలక దీన పుత్రాణ దక్ష వరబీతి శూల ఖడ్గారకర ఆదివ్య సమస్త రోగరణ జయత్రే పాటే హోమే వినియోగ స్వాహ. ఘంటా శూల హలాని శంఖములే చక్రం ధనుస్స या देवी सर्वभूतेषु लज्जाभयं स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु शान्तिभूतेषु श्रद्धाभयं नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु लक्ष्मीरूपेण नमः स्वाहा या देवी सर्वभूतेषु क्रान्तिरूपेण संस्थिता नमस्तस्यै स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो स्वाहा नमस्तस्यै स्वाहा नमस्तस्यै नमो नमः स्वाहा सुतासुरे स्वाहा या साम्प्रतं देवै समेतयाय हिमाचल सदाश्रया स्वाहा ततो अंबिका परम रूपं विग्रहाणां सुमनोहरं ततश्च चण्डो मुन्नश्च प्रत्यो शुम्भणि शुम्भयो स्वाहा ताभ्यां शुम्भाख्याता साजीवयामास चक्रैश्च मुण्डक्षित्तै महासरसरै स्वाहा तानि चक्राण्यनेकानि ईशमानानि तन्मुखं वपुर्हिता कविं सा चास्य केशेषु शिरस्ते नाणि चन्द्रस्य काले च गृहीत्वा चण्डमुण्डे च सा चण्डा प्रकाण्डः स उवाचकालीं कल्याणी ललितं चण्डिकावद स्वाहा तस्मात् चण्डं च ఓం క్లీం స్మా సరస్వత్యై నమః స్వాహ. స్వస్తి శ్రీ మార్కండ పురాణ సావర్ణికే మన్వంతరే దేవిమత్యే చండముండ వధో నామ సప్తమాధ్యాయ సంపన్నం స్వాహ. క్లీం శ్రీ మాతంగి విచ్చే నారాయ సర్వమంగళ విగ్రహ కర్పూర బీజాయుష్టై కాళీ చాముండదే మహా సరస్వతి భోగి బల నాగవల్లి ధలజ సంయుక్తం కోక్షమార్చిత అభ్య సకృతం కోష్మండగండం మహా సమర్పయిన భగవత్ సప్తవింశతి మంత్రాత్మక సప్తమాధ్యాయ దేవత మత్త మాతంగ కలాం సంబంధగమన మధ్యామోద భరత కుందరదన అలి పూర్ణేందు బింబవదన చంచల సౌందర్య చంద్రభువన ప్రేమ నిశ్చంతి కరుణాకటాక్ష విమల కడకర రత్న ఇంగిరిజాల మంజురదన శ్రీ మాతంగ సప్తచండికా ప్రేతం సర్వ ఓం అరుణాం కరుణాం తరంగితాక్షీం ధృతపాశాంకుశపుష్పైః అహమిత్యేవ విభావే భవానీం స్వాహా. ఓం ఋషిరోవాచ స్వాహా. చండే చ నిపదే దైత్యే ముండే చ వినిపాదే అసురేశ్వర స్వాహా. తథా కోపపరాధీనా చేతారా శుభాపరాభవాన్ స్వాహా. అస్య సర్వబలై దైత్యా షడశీతిరుదాయుధాత స్వాహా. కోటి వీర్యాణి పంచాశదస్రాణాం కులాని why శతం కులాని ధూమ్రాణాం నిర్గచ్చంతు మమాగ్నేయ స్వాహా. నిర్జగామః సైన్య సహస్రైः స్వాహా. ఆయాంతం జనంతరం స్వాహా. తదా సింహ మహానాదామతీవ కృతవాన్ నృపా ఘంటాస్వనేన తన్నాద అంబికా శోభపందయత్ స్వాహా. నరుఢ్యా సింహ ఘంటానాం నాదా పూజ దిగ్ముఖా నినాద విభీషణైకాలి జిఖ్యే విస్తారిదానన స్వాహా. తం నినాద సింహం తదా కాళే సరోషై పరివారిత స్వాహా. ఏతస్మిన్నంతరే భూప వినాశాయ భవాయామరసింహాణామతివీర్యబలానుదా స్వాహా. బ్రహ్మేశ్వరో విష్ణునా తతేంద్రస్య చ శక్తయా శరీరేభ్యో వినిశ్రమ్య తద్రూపై చండికాయాం స్వాహా. యస్య దేవస్య యుద్ధమాయేయౌ స్వాహా. हंसयुक्तविमानाग्रे साक्षि उत्तराकमण्डलम् आयाता ब्रह्मणशक्ति ब्रह्मणि सापि दीयते स्वाहा वाहनां योद्धुमव्यायो दैत्यान् अम्बिका गुहरूपिणी स्वाहा तथैव वैष्णवी शक्तिः गरुडोपरिसंस्थिता रूपं या पुत्रतो हरे शक्तिः साप्येयौ पुत्रा वारायिं विपरीतनं स्वाहा नारसिंहे नृसिंहस्य प्रतिसदृशं वपुः प्राप्ता तत्र सपक्षेपा चक्रनक्षत्रसंहतिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याः चण्डिकां स्वाहा ततो देवी शरीर यूयं प्रयात पातालं यदि जीवत्तुमिच्छता स्वाहा बलावाले पातत चेत् भवन्तो युद्धकाङ्क्षिणः शिल्पाख्यातं महासुरः अमर्षा पूरिता जग्मुः यत्र कात्यायनी तदा स्वाहा तदा प्रथमावाग्रे कुबेराय वैश्रवणाय महाराजाय नमः। ॐ नमो यक्षाय कुबेराय वैश्रवणाय प्रधान्य तसय्यसायिने नमो वयं वैश्रवणाय कुमे समे कामानुकाम कामाय मह्यं कामे सर्वात्मा संयोग बीजात्मने स्वाहा मम काली विच्चे स्वाहा महालक्ष्मी विच्चे स्वाहा जय नमः स्वाहा जय स्वाहा स्वाहा राय स्वाहा जय स्वाहा नंदाय स्वाहा नंदियाय स्वाहा नागम्प्रिय स्वाहा स्वाहा ब्राह्मी स्वाहा अग्रिय स्वाहा यमाय स्वाहा नैर्व्य स्वाहा वरुणाय स्वाहा वायुवे स्वाहा सोमाय स्वाहा वज्राय स्वाहा शक्तिये स्वाहा नंदाय स्वाहा नगाय स्वाहा कृत्ये स्वाहा कृत्ये स्वाहा कृत्ये स्वाहा दयाय स्वाहा दुष्टे स्वाहा पुष्टे स्वाहा मात्रे स्वाहा। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते स्वाहा। कृते नमः। ಜರುಗು ಸ್ವಾಮಿ. द्विः त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश. నేను స్వాకారం చెప్పినప్పుడు అందులో పెట్టండి. పూర్ణావతి సర్వం why పూర్ణావతి సర్వమిదమై పూర్ణావతి అస్య మేవా ప్రతిష్టతి పూర్ణావతి ముహూర్తో సుముహూర్తో అస్తు. అదుందా పోయినా पूर्णमेवावशिष्यते. ॐ सर्वं मे पूर्णं स्वाहा. ॐ सर्वं मे पूर्णं स्वाहा. ॐ सर्वं वै पूर्णं स्वाहा. सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु. लोकाः समस्त सुखिनो भवन्तु. ॐ शान्ति शान्ति शान्ति. ओम आदित्य नमः स्वाहा. ओम हनुमते नमः स्वाहा. ओम सरस्वती नमः स्वाहा. देवता अक्षतां समर्पयामि. बोलो यज्ञ भगवान की जय. जगदाम्ब माता की जय. సాయి ఫ్లెక్స్ అయ్యాడా కొంచెం వెనక జరగమని. వస్వాదచ్చ విదర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఐం హ్రీం క్లీం చాముండాయ విచ్చే శ్రీ మహాకాళీ మహాలక్ష్మణ సర్వదేవతాభ్య నమః. మహానైవేద్యం జయ జయ చౌడేశ్వరి విఠలమృగానాభితిలకం కుటిలమణుజహారిణి విఠలమృగానాభితిలకం కుటిలమణుజహారిణి జడరసింహవాహిని జయ శంఖచక్రధారిణి జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి మధువిరోధ శ్రవణ కౌళం నమో భగవతి మధువిరోధ శ్రవణ కౌశిత మనమోహిని జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి శుంభది శుంభ జయ జయ మంగళంబు జయ జయ చౌడేశ్వరి జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి మధ్యమాం సరుధిరపానం మదన రూపరంజని మధ్యమాం సరుధిరపానం మదన రూపరంజని సత్వగుణాసు సంపన్నమహిషాసురమర్దిని జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి జయ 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 మంగళంబు జయ జయ చౌడేశ్వరి సృష్టి నిర్మిత కౌరవ శుద్ధ శక్తి రూపిణి అక్షంతలు తీసుకోండి. ఆవాహనం న జానామి న జనం విసర్జనం మాతాం దేవానజనం కిం పదాం పరమేశ్వరి మంత్రజీనం కిం హ్రీం క్లీం చాముండాయ విచ్చే శ్రీ మహాకాళీ మహాలక్ష్మాస దేవతాభ్య నమః. అపరాధ క్షమాపణం సమర్పయామి. గతం పాపం గతం దుఃఖం గతం దారిద్ర్యమేవ చ ఆగతా సుఖ సంపత్తి పుణ్యచ్చాదవదర్శనాత్ వగ్న సర్వోపదార్థ పుష్పాక్షతాం సమర్పయామి. నమస్కరోమి. అనేన యథాశక్త్యా చ భవతి శ్రీ జగదంబా శ్రీ మహాకాళీ మహాలక్ష్మా సరస్వతి ప్రీతాం శక్తిభ్యో నమః. సర్వోపచారార్థ గంధాక్షతాం సమర్పయామి. యదక్షరపదభ్రష్టం మాత్రహీనంతి యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవి నారాయణి నమోస్తుతే. అక్షంతలేయండి, 9 గుండీలు వేయండి. निकल मनसे इंद्रियैर्वा बुद्ध्यात्मना वा प्रकृति स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। नयनजं वा मानसं वा अपराधं विदितमविदितं वा सर्वमि भगवद्गीतायां यत्करोषि यदश्नासि यज्ञचण्डी पारायणासहिता होमकर्म तद्भगवते परमेश्वर अनेन सप्रसाद चण्डी होम नारायण मुकुंद कृष्ण राम प्रियतामिति वदन्ति तेषां समर्प श्री भगवती परमं समर्पयामि इति।